सुप्रभातं भ्राता। सुप्रभातम्। उपविशतु। आं भ्राता। कथमस्ति भ्राता? बहु सम्यक् अस्मि। भवान् कथम् अस्ति? आं भ्राता, अहमपि सम्यक् अस्मि। भ्राता। किमपि चिन्तयति वा? आं भ्राता, मम मनसि एकः प्रश्नः अस्ति। किं भवतां प्रश्नः? कृते एकं साहाय्यम् आवश्यकम्। एवं वा? किं साहाय्यं वदतु। भ्राता, एते चत्वारः वर्णाः एते मम पार्श्वे एकं शङ्कां नीत्वा आगतवन्तः। एवं वा? का शङ्का? विस्तरेण वदतु। आं भ्राता, एषः ब्राह्मणः, एषः क्षत्रियः, आम्। एषः वैश्यः, एषः शूद्रः। भ्राता, एतेषां मनसि एकः प्रश्नः अस्ति। मरणाशौचे कः वर्णः कदा शुद्धिर्भवति? एतेषां विषये शास्त्रे किमपि प्रमाणम् अस्ति वा? कृपया मार्गदर्शनं ददातु। आम्, अस्ति एव। तर्हि अस्तु, सर्वे उपविशन्तु, श्रद्धया शृण्वन्तु। शास्त्रे किं प्रमाणम् अस्ति अधुना पश्यामः। आं भ्राता। अस्तु, शास्त्रे किं प्रमाणं वर्तते सर्वे श्रद्धया पश्यन्तु। एषः श्लोक मनुस्मृते एव अस्ति। कुत्र अस्ति? मनुस्मृते। मनुस्मृते पंचमाध्याये पश्यामः किं श्लोकम्। शुद्धेत विप्रो दशाहेन द्वादशाहेन भूमिपः वैश्यः पंचदशाहेन शूद्रः मासेन शुध्यति। पुनः एकवारं पठामि, भवन्तः शृण्वन्तु। शुद्धेत विप्रो दशाहेन द्वादशाहेन भूमिपः वैश्यः पंचदशाहेन शूद्रो मासेन शुध्यति। पश्यामः एतस्य श्लोकस्य कः आशयः। शुद्धेत विप्रो दशाहेन। शुद्धेत, शुद्धिर्भवति। कः? विप्रः। विप्रः नाम यः वेदवित्, यः ब्राह्मणः, सः शुद्धिर्भवति। कदा? दशाहेन। कदा? पश्यन्तु वैभो। ब्राह्मणः, विप्रः नाम ब्राह्मणः एव। ब्राह्मणः दशाहेन नाम दशम दिवसे शुद्धिर्भवति। अनन्तरं कः? द्वादशाहेन भूमिपः। भूमिपः नाम क्षत्रियः। क्षत्रियः कदा शुद्धिर्भवति? द्वादशाहेन। द्वादशाहेन नाम द्वादश दिवसे। अत्र किम् अस्ति? भूमिपः। यः भूमिं पाति, यः भूमिं पालयति, सः भूमिपः। अर्थात् क्षत्रियः, राज्ञः। सः कदा शुद्धिर्भवति? द्वादशाहेन नाम द्वादश दिवसे सः मरणाशौचे शुचिर्भवति। अनन्तरं वैश्यः, तृतीयवर्णः वैश्यः। वैश्यः कदा शुद्धिर्भवति? वैश्यः पंचदशाहेन। वैश्यः कदा? पंचदशाहेन नाम पंचदश दिवसे तस्य शुद्धिर्भवति। यदि तस्य गृहे कोऽपि मृतः चेत् तर्हि कदा शुद्धिर्भवति? पंचदश दिने एव। अनन्तरम् अन्तिमत्वेन चतुर्थवर्णत्वेन शूद्रः गृह्यते। सः शूद्रः यदि तेषां गृहे कोऽपि जनः म्रियते तर्हि सः कदा शुद्धिर्भवति? शूद्रः मासेन शुध्यति। कदा? मासेन नाम 30 दिवसे शूद्रः शुद्धिर्भवति। एवं रूपेण चत्वारः वर्णाः सन्ति। तेषां शुद्धिक्रमः मनुस्मृते पंचम अध्याये कुत्र अस्ति? अवगतवन्तः वा? मनुस्मृते अस्ति। एवं कस्मिन् अध्याये? पंचम अध्याये अस्ति। सर्वे अवगतवन्तः वा? अस्तु, पुनः एकवारं श्लोकं पठामि, सर्वे श्रद्धया शृण्वन्तु। शुद्धेत विप्रो दशाहेन द्वादशाहेन भूमिपः वैश्यः पंचदशाहेन शूद्रो मासेन शुध्यति। अस्तु, धन्यवादः।